श्रीलक्ष्मीकवचम् अथ श्रीलक्ष्मीकवचं तन्त्रोक्तम्। ॐ अस्य श्रीलक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मी प्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे जाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धन विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्र समालिख्य रोचना कुङ्कुमेन तु धारणाद गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेत् यदि कण्ठे च अथवा वामबाहुके। यः पठे नियतो भक्त्या स एव विष्णुवत् भवेत् मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद्वापि शृणुयाश्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिम्। संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धरणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनी। शृणुयाद् यः शुद्धबुद्धया दौमासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते। पठनान्मास मध्यतः लिखित्वा भोजपत्रे च अथवा ताडपत्रके स्थापयेन नित्यं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद् धारयेद्वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसे ध्रुवम्। श्रीतन्त्रोक्तं श्रीलक्ष्मीकवचं सम्पूर्णम्। श्रीलक्ष्मीकवचम् अथ श्रीलक्ष्मीकवचं तन्त्रोक्तम्। ॐ अस्य श्रीलक्ष्मीकवचस्तोत्रस्य
श्री ईश्वरो देवता अनुष्टुप् छन्दः श्री लक्ष्मी प्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे जाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्ण मोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूट निवासिनी भयं हरतु भक्तानां भवबन्धन विमुच्यतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्र समालिख्य रोचना कुङ्कुमेन तु धारणादगलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेत् यदि कण्ठे च अथवा वामबाहुके। यः पठे नियतो भक्त्या स एव विष्णुवत् भवेत् मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद् वापि शृणुयाश्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिम्। संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धरणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनी। शृणुयाद् यः शुद्धबुद्धया दौमासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मास मध्यतः। लिखित्वा भोजपत्रे च अथवा ताडपत्रके स्थापयेन नित्यं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद् धारयेद्वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसे ध्रुवम्। श्रीतन्त्रोक्तं श्रीलक्ष्मीकवचं सम्पूर्णम्। श्रीलक्ष्मीकवचम् अथ श्रीलक्ष्मीकवचं तन्त्रोक्तम्। ॐ अस्य श्रीलक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मी प्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे जाग्रतः पातु
कमला पातु पृष्ठतः, नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी, रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु, विशालाक्षी योगमाया कौमारी चक्रिणी तथा, जयदात्री धनदात्री पाशाक्षमालिनी शुभा, हरिप्रिया हरिरामा जयंकरी महोदरी, कृष्णपरायणा देवी श्रीकृष्ण मोहिनी, जयंकरी महारौद्री सिद्धिदात्री शुभंकरी, सुखदा मोक्षदा देवी चित्रकूट निवासिनी, भयं हरतु भक्तानां भवबन्धन विमुच्यतु, कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता, त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्, एतत् कवचस्य पठनं धनपुत्रविवर्धनं, भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्, भूर्जपत्र समालिख्य रोचना कुङ्कुमेन तु, धारणादगलदेशे च सर्वसिद्धिर्भविष्यति, अपुत्रो लभते पुत्रं धनार्थी लभते धनं, मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः, गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्, धारयेत् यदि कण्ठे च अथवा वामबाहुके, यः पठे नियतो भक्त्या स एव विष्णुवत् भवेत्, मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले, पठेद् वा पाठयेद् वापि शृणुयाश्रावयेदपि, सर्वपापविमुक्तः स लभते परमां गतिं, संकटे विपदे घोरे तथा च गहने वने, राजद्वारे च नौकायां तथा च रणमध्यतः, पठनाद् धरणादस्य जयमाप्नोति निश्चितम्, अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि, सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनी, शृणुयाद् यः शुद्धबुद्धया दौमासो विप्रवक्त्रतः, सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते, मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि, रोगी रोगाद् विमुच्यते पठनान्मास मध्यतः, लिखित्वा भोजपत्रे च अथवा ताडपत्रके, स्थापयेन नित्यं गेहे नाग्निचौरभयं क्वचित्, शृणुयाद् धारयेद्वापि पठेद्वा पाठयेदपि, यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः, बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी, आद्याशक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी, धारके पाठके चैव निश्चला निवसे ध्रुवम्, श्रीतन्त्रोक्तं श्रीलक्ष्मीकवचं सम्पूर्णम्। श्रीलक्ष्मीकवचम् अथ श्रीलक्ष्मीकवचं तन्त्रोक्तम्। ॐ अस्य श्रीलक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मी प्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे जाग्रतः पातु, कमला पातु पृष्ठतः, नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी, रामपत्नी तु प्रत्यंगे
रामेश्वरी सदावतु। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयदात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयंकरी महोदरी। कृष्णपरायणा देवी श्रीकृष्ण मोहिनी। जयंकरी महारौद्री सिद्धिदात्री शुभंकरी। सुखदा मोक्षदा देवी चित्रकूट निवासिनी। भयं हरतु भक्तानां भवबन्धन विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्र समालिख्य रोचना कुङ्कुमेन तु। धारणाद गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं। मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेत् यदि कण्ठे च अथवा वामबाहुके। यः पठे नियतो भक्त्या स एव विष्णुवत् भवेत्। मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद् वापि शृणुयाश्रावयेदपि। सर्वपापविमुक्तः स लभते परमां गतिं। संकटे विपदे घोरे तथा च गहने वने। राजद्वारे च नौकायां तथा च रणमध्यतः। पठनाद् धरणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि। सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनी। शृणुयाद् यः शुद्धबुद्धया दौमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते। मृतवस्सा जीववस्सा त्रिमासं श्रवणं यदि। रोगी रोगाद् विमुच्यते पठनान्मास मध्यतः। लिखित्वा भोजपत्रे च अथवा ताडपत्रके। स्थापयेन नित्यं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद् धारयेद्वापि पठेद् वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसे ध्रुवम्। श्रीतन्त्रोक्तं श्रीलक्ष्मीकवचं सम्पूर्णम्। श्रीलक्ष्मीकवचम् अथ श्रीलक्ष्मीकवचं तन्त्रोक्तम्। ॐ अस्य श्रीलक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मी प्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे जाग्रतः पातु कमला पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयदात्री धनदात्री
पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धन विमुच्यतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम् भूर्जपत्र समालिख्य रोचना कुङ्कुमेन तु धारणादगलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेत् यदि कण्ठे च अथवा वामबाहुके यः पठे नियतो भक्त्या स एव विष्णुवत् भवेत् मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले पठेद् वा पाठयेद् वापि शृणुयाश्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धरणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनी शृणुयाद् यः शुद्धबुद्धया दौमासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मास मध्यतः लिखित्वा भोजपत्रे च अथवा ताडपत्रके स्थापयेन नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसे ध्रुवम् श्रीतन्त्रोक्तं श्रीलक्ष्मीकवचं सम्पूर्णम् श्रीलक्ष्मीकवचम् अथ श्रीलक्ष्मीकवचं तन्त्रोक्तम् ॐ अस्य श्रीलक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मीप्रीत्यर्थे पाठे विनियोगः ॐ लक्ष्मी मे जाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमोहिनी
जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूट निवासिनी भयं हरतु भक्तानां भवबन्धन विमुच्यतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम् भूर्जपत्र समालिख्य रोचना कुङ्कुमेन तु धारणादगलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेत् यदि कण्ठे च अथवा वामबाहुके यः पठे नियतो भक्त्या स एव विष्णुवत् भवेत् मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले पठेद् वा पाठयेद् वापि शृणुयाश्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धरणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनी शृणुयाद् यः शुद्धबुद्धया दौमासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवस्सा जीववस्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मास मध्यतः लिखित्वा भोजपत्रे च अथवा ताडपत्रके स्थापयेन नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद् धारयेद्वापि पठेद् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसे ध्रुवम् श्रीतन्त्रोक्तं श्रीलक्ष्मीकवचं सम्पूर्णम् श्रीलक्ष्मीकवचम् अथ श्रीलक्ष्मीकवचं तन्त्रोक्तम् ॐ अस्य श्रीलक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मी प्रीत्यर्थे पाठे विनियोगः ॐ लक्ष्मी मे जाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूट निवासिनी
भयं हरतु भक्तानां भवबन्धन विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्र समालिख्य रोचना कुङ्कुमेन तु धारणादगलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेत् यदि कण्ठे च अथवा वामबाहुके। यः पठे नियतो भक्त्या स एव विष्णुवत् भवेत्। मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद् वापि शृणुयाश्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिम्। संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धरणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनी। शृणुयाद् यः शुद्धबुद्धया दौमासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते। मृतवस्सा जीववस्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते। पठनान्मास मध्यतः लिखित्वा भोजपत्रे च अथवा ताडपत्रके स्थापयेन नित्यं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद् धारयेद्वापि पठेद्वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसे ध्रुवम्। श्रीतन्त्रोक्तं श्रीलक्ष्मीकवचं सम्पूर्णम्। श्रीलक्ष्मीकवचम् अथ श्रीलक्ष्मीकवचं तन्त्रोक्तम्। ॐ अस्य श्रीलक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मीप्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे जाग्रतः पातु कमला पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयदात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयङ्करी महोदरी। कृष्णपरायणा देवी श्रीकृष्णमोहिनी। जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धन विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता।
त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्र समालिख्य रोचना कुङ्कुमेन तु धारणादगलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेत् यदि कण्ठे च अथवा वामबाहुके। यः पठे नियतो भक्त्या स एव विष्णुवत् भवेत्। मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद् वापि शृणुयाश्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिम्। संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धरणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनी। शृणुयाद् यः शुद्धबुद्धया दौमासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते। पठनान्मास मध्यतः लिखित्वा भोजपत्रे च अथवा ताडपत्रके स्थापयेन नित्यं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद् धारयेद्वापि पठेद् वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसे ध्रुवम्। श्रीतन्त्रोक्तं श्रीलक्ष्मीकवचं सम्पूर्णम्। श्रीलक्ष्मीकवचम् अथ श्रीलक्ष्मीकवचं तन्त्रोक्तम्। ॐ अस्य श्रीलक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मी प्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे जाग्रतः पातु कमला पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयदात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयङ्करी महोदरी। कृष्णपरायणा देवी श्रीकृष्णमोहिनी। जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धन विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं
भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्र समालिख्य रोचना कुङ्कुमेन तु धारणादगलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनम् मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेत् यदि कण्ठे च अथवा वामबाहुके। यः पठे नियतो भक्त्या स एव विष्णुवत् भवेत् मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद्वापि शृणुयाश्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिम्। संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद् धरणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनी। शृणुयाद् यः शुद्धबुद्धया दौमासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते। मृतवस्सा जीववस्सा त्रिमासं श्रवणं यदि रोगी रोगाद् विमुच्यते पठनान्मास मध्यतः। लिखित्वा भोजपत्रे च अथवा ताडपत्रके स्थापयेन नित्यं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसे ध्रुवम्। श्रीतन्त्रोक्तं श्रीलक्ष्मीकवचं सम्पूर्णम्। श्रीलक्ष्मीकवचम् अथ श्रीलक्ष्मीकवचं तन्त्रोक्तम्। ॐ अस्य श्रीलक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मीप्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे जाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु। विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयङ्करी महोदरी। कृष्णपरायणा देवी श्रीकृष्णमोहिनी। जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धन विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनम् भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्र समालिख्य रोचना कुङ्कुमेन तु
धारणादगलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं, धनार्थी लभते धनम्, मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं, वन्ध्या च गर्भिणी भवेत्। धारयेत् यदि कण्ठे च अथवा वामबाहुके। यः पठे नियतो भक्त्या स एव विष्णुवत् भवेत्। मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद् वापि शृणुयाश्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिम्। संकटे विपदे घोरे तथा च गहने वने, राजद्वारे च नौकायां तथा च रणमध्यतः। पठनाद् धरणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि। सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनी। शृणुयाद् यः शुद्धबुद्धया दौमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद् विमुच्यते पठनान्मास मध्यतः। लिखित्वा भोजपत्रे च अथवा ताडपत्रके। स्थापयेन नित्यं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद् धारयेद्वापि पठेद् वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसे ध्रुवम्। श्रीतन्त्रोक्तं श्रीलक्ष्मीकवचं सम्पूर्णम्। श्रीलक्ष्मीकवचम् अथ श्रीलक्ष्मीकवचं तन्त्रोक्तम्। ॐ अस्य श्रीलक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मीप्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे जाग्रतः पातु, कमला पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयदात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयङ्करी महोदरी। कृष्णपरायणा देवी श्रीकृष्णमोहिनी। जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धन विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्र समालिख्य रोचना कुङ्कुमेन तु। धारणादगलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं, धनार्थी लभते धनम्,
मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेत् यदि कण्ठे च अथवा वामबाहुके। यः पठे नियतो भक्त्या स एव विष्णुवत् भवेत्। मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद् वा पाठयेद् वापि शृणुयाश्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिम्। संकटे विपदे घोरे तथा च गहने वने। राजद्वारे च नौकायां तथा च रणमध्यतः। पठनाद् धरणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि। सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनी। शृणुयाद् यः शुद्धबुद्धया दौमासो विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि। रोगी रोगाद् विमुच्यते पठनान्मास मध्यतः। लिखित्वा भोजपत्रे च अथवा ताडपत्रके। स्थापयेन नित्यं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद् धारयेद्वापि पठेद् वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मी भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसे ध्रुवम्। श्रीतन्त्रोक्तं श्रीलक्ष्मीकवचं सम्पूर्णम्।